ॐ श्रौत्रार्हन्ति जनिर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाधिकथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य तत्र द्वितीयस्य पादस्य अन्तिमः अष्टमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। पादश्चायं सम्पन्नः। तत्र सर्वादौ द्युतेर्भिन्नादेश्चतः इति सूत्रं पठितम्। द्युत इति धातोः इसिन् इति प्रत्ययः भवति। धातोः आदिवर्णस्य दकारः यः अस्ति तस्य स्थाने जकारादेशः भवति। ज्योतिः इति वस्तुतः प्रातिपदिकं ज्योतिस् इति साधितं, ज्योतिः इति रूपं तत्र साधितं। ततः वसौरुचेः संज्ञायाम् इति सूत्रं पठितं। वसुशब्दे उपपदे रुचधातोः इसिन् इति प्रत्ययः भवति संज्ञाविषये। तदनन्तरं तत्र वसुरोचिः इति उदाहरणं यज्ञार्थे साधितं। ततः भुवः कित् इति सूत्रं पठितं। भूधातोः इसिन् प्रत्ययः भवति, सः च कित् भवति। भुविः इति उदाहरणं साधितं। ततः सहोधश्च इति पठितं। सः धातोः इसिन् इति प्रत्ययः भवति, हकारस्य धकारश्च। सधिरनड्वान् इति सधिः इति उदाहरणं तत्र साधितं। ततः पिबते स्थुकु इति पठितं। नाम पाधातोः इसिन् इति प्रत्ययः भवति, धातोः च थुगागमः भवति। पाथिः इति साधितं, तस्य अर्थः चक्षुः अपि च समुद्रः इति भवति इति तत्र उक्तम्। तदनन्तरं जने रुसिः, जनधातोः उसि इति प्रत्ययः भवति। जनुः जनं जननम् इति साधितम्, अथवा जन्म इति। जनुः इति रूपं, जन्म जननम् अनयोः अर्थयोः साधितम्। ततः मनेर्धश्छन्दसि इति सूत्रं पठितं। मनधातोः तत्र उसि इति प्रत्ययः भवति, धातोः च नकारस्य धकारः इति आदेशः च भवति। मधुः इति साधितं। ततः अर्तिप्रुवपि यजितनिधनि तपिभ्यो नित् इति सूत्रं पठितम्। तत्र ऋपृवप इत्यादिभ्यः धातुभ्यः उसि इति प्रत्ययः भवति। निद्वद्भावः च तस्य स्वरार्थः भवति। तत्र अरुः वपुः यजुः तनुः धनुः इत्यादीनि रूपाणि साधितानि। तपुः इत्यपि अन्ते। तपुः सूर्याग्निशत्रुषु इत्युक्तम्। ततः एतेरणिच्च इति सूत्रं पठितम्। इणधातोः उसिति प्रत्ययः भवति, तस्य णिदोद्भावः च भवति। आयुः इति रूपं साधितम्। आयुस् इति शब्दस्य आयुः, आयुषी, आयुंषी इत्यादीनि रूपाणि दृष्टानि। ततः चक्षेः शिच्च इति सूत्रं पठितं। चक्षधातोः उसि प्रत्ययः भवति, तस्य शित्वञ्च अत्र भवति। तत्र शित्वा सार्वधातुकत्वेन ज्ञायादेशो न भवति इति एतदर्थं शित्वारोपः। चक्षुः इति रूपं साधितं। ततः मुहेः किच्च इति अग्रिमं सूत्रं पठितं। मुहधातोः उसि प्रत्ययः भवति, तस्य किदोद्भावः च आरोप्यते। तत्र मुहुः इति साधितं पुनः इत्येतस्मिन् अर्थे अव्ययम्।
ततः बहुलमन्यत्रापि इति सूत्रं पठितं। तत्र जने रुसिः इत्यतः उसि इत्येतस्य अनुवृत्तौ नाम अन्येभ्यः अपि धातुभ्यः दृश्यते उसि इति प्रत्ययः। आचक्षुः परिचक्षुः इति साधितं प्रपञ्चार्थमिदम् इत्युक्तम् इति अस्माभिः प्रतिपादितं। ततः कृ वृञ्च्यति एतेभ्यः धातुभ्यः श्वर्च प्रत्ययविधायकं सूत्रं वृञ्चतिभ्यः श्वर्च इति। कर्बरः व्याघ्रराक्षसः, गर्वरः अहङ्कारी, शर्वरी रात्रिः, वर्वरः चत्वरः चत्वरम् इत्यादीनि उदाहरणानि अत्र दृष्टानि। ततः नौसदेः इति सूत्रं पठितम्। नि उपपदे सति सदधातोः श्वर्च इति प्रत्ययः भवति। निषद्वरः तुजम्बालः इति पुंलिङ्गे उदाहरणं दृष्टं। निषद्वरी इति तु स्त्रीलिङ्गे रात्र्यर्थे उदाहरणं दृष्टम् इति इमानि सूत्राणि अत्र अस्माभिः पठितानि। अधुना अयम् अस्माकं क्रमे द्वितीयस्य पादस्य अन्तिमः अष्टमः पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिषु तृतीयस्य पादस्य आरम्भः भवति। तृतीयस्य पादस्य प्रथमः पाठः अधुना आरभ्यते। तत्र व्याख्याता कथयति अथ तृतीयः पादः प्रथमं सूत्रं प्रति इङ्गितं च करोति। चित्वर छत्वर धीवर मूले समग्रं सूत्रं पश्यामः। चित्वर छत्वर धीवर पीवर मीवर चीवर तीवर नीवर गह्वर कट्वर संयद्वराः एवं भवति सूत्रम्। तत्र चित्वरादीनाम् इतरेतरयोगद्वन्द्वः भवति। मूले कथयति एकादश श्वर्च् प्रत्ययान्ताः निपात्यन्ते। इतः पूर्वम् अस्माभिः गतपादस्य अन्ते श्वर्च् प्रसङ्गः दृष्टः खलु। कृ श्वर्च् इति। अतः एतेपि अस्मिन् पादे अपि श्वर्च् प्रत्ययान्ताः एते केचन शब्दाः अत्र निपात्यमानाः वर्तन्ते। एवं किल। तर्हि प्रकृते व्याख्याता कथयति एते श्वर्च् प्रत्ययान्ताः निपात्यन्ते इत्यर्थः। अस्तु, तत्तु पठितमेव। ततः निपातनमेव आह अनयोस्तकार इति। मूले छिदिर् छद् अनयोः तकारोन्तादेशः। छिदेर् गुणाभावश्च नाम छिदेः गुणः न भवति इति भावः। एवं खलु। तर्हि छिद् वर अर्थात् श्वरचः वर इति अवशिष्यते। छिद् वर दकारस्य तकारः चित् वर। एवं खलु। चित्वरो धूर्तः एवं खलु इति। यस्य व्यवहारः सम्यक् न भवति, दौर्त्यं यः आचरति सः। छत्वर इत्यत्र छद् अस्ति, अत्रापि दकारस्य तकारः। छत्वरो गृहकुञ्जयोः इति कथयति। गृहम् इति अर्थः, कुञ्जः इति च अर्थः भवति। पर्णशालाविशेषोऽपि अर्थः अस्य भवति। व्याख्याता कथयति छदिर्द्वैधीकरणे छद अपवारणे आभ्यां श्वर्च् प्रत्ययः तत्सन्नियोगेन धातोस्तकारान्तादेशः गुणाभावश्च निपात्यते इत्यर्थः। चित्वरच्छेदने द्रव्ये धूर्ते वैरिणि च त्रिषु इति मेदिनी। सम्यक्। चत्वरशब्दस्य अपि अर्थः मूले उक्तः एव, अतः व्याख्यात्रानुक्तः। चित्वरशब्दविषये तु कोशप्रमाणं दर्शितं भवतु।
धीवर इति शब्दः अस्ति तृतीयः अग्रिमः सूत्रे। धीवरः कैवर्तः इति कथयति। व्याख्याता कथयति डुधाय धारणपोषणयोः अस्मात् श्वरचि धावर धातोः अन्त्यस्य ईत्वन्निपात्यते इत्यर्थः। अतः धीवर इति जायते। कैवर्तः नाम नाविकः अथवा मीनानां ग्रहणं यः करोति सः वा। ततः पापाने इति धातुना पीवर इति अस्ति खलु, तत्र किं निपात्यते इति कथयति व्याख्याता। एवं पापाने मामाने आभ्यां मीवर इत्यपि अस्ति खलु, कथयति श्वरचि ईत्वं निपात्यते इत्यर्थः। अतः तत्र पीवर मीवर इति भवति। पीवरः स्थूलः इत्युक्तं मूले, मीवरः हिंसकः इति च उक्तम्। व्याख्याता कथयति कैवर्ते दाशधीवरौ पीव्नी तु स्थूलपीवरे इत्यमरः। मीवर इति डूमीय हिंसायाम् इत्यस्मात् श्वरचि साधुः नाम मीवर इत्यपि धात्वन्तरेणापि भवितुमर्हति इति। मामाने इत्येतस्य अपि मीवर इत्युक्तं पूर्वम् ईत्वं निपाते, परन्तु मीवर इति पृथक्तया पुनः कथयन् अस्ति। वस्तु डुमीय हिंसायाम् इत्येतस्य एव स्वीकारः अत्र वरः। मा धातुं स्वीकृत्य पुनः तस्य निपातनापेक्षया हिंसकः इत्येव खलु अर्थः अपेक्षितः। अतः मी धातोः श्वरचि मीवर इति रूपं साधनीयम्। एवं खलु यथा व्याख्यात्र एवम् आरब्धं खलु, एवं पापाने मामाने आभ्यां श्वरचि ईत्वं निपात्यते तथा। तर्हि मीवरशब्दव्याख्यानं यदि भवान् पृथक्तया कुर्वन् अस्ति तर्हि मा धातुमादाय मीवरशब्दस्य रूपसिद्ध्यर्थं यत्नः कुतः? हिंसार्थकः कदाचित् न लभ्येत, अपि च धातूनाम् अनेकार्थत्वकल्पनया हिंसार्थकल्पने गौरवं स्यात् इत्यपि अस्ति। अस्तु, अग्रिमः शब्दः मूले दृश्यते चीवर इति। तत्र चियचयने इत्यस्मात् श्नुविकरणात् श्वरचि दीर्घो निपात्यते इत्यर्थः। चीवर इति सिद्ध्यति। चीवरं भिक्षुकप्रावरणम् इति कथयति। भिक्षुकस्य वस्त्रविशेषः चीवरम् इत्युच्यते। अग्रे तीवर इति अस्ति, तत्र कथयति व्याख्यातः तायरि पूजानिशामनयोः तायरि इति धातुः वर्तते। अस्मात् श्वरचि लोपो विवरोलिति यलोपः किमायातं तावर ईतुं निपात्यते आकारस्य ईकारः। यद्वा किं कथयति तीवधातुः इत्यपि एकः धातुः। तीवधातोः प्रत्यये धातोः यदनन्तरं विसर्गः योजनीयः। भवतां टीका ग्रन्थे अस्ति चेत् क्लेशो नास्ति। यद्वा तीवधातोः प्रत्यये नाम श्वरच इति प्रत्यये धातो लोपः इति वलोपे रूपं क्षन्तव्यं लोपविवरोलि इति वलोपे रूपं सम्यक्। तीवरः जातिविशेषः इति कथयति। अस्तु, नीवरः परिव्राट्, नीवरशब्दः अस्ति खलु मूले, तत्र किं निपात्यते इति कथयति व्याख्याता। नीयप्रापणे इत्यस्मात् श्वरचिरूपं नीवर इति सिद्ध्यति। गह्वर इत्यत्र अस्तु, नीवर इत्यस्य अर्थः ज्ञातः खलु, परिव्राट् इति। अग्रे गह्वर इति दृश्यते। गह्वर इत्यत्र गाहतेरिति मूले उक्तं खलु, गाहतेर् ह्रस्वत्वं। गाह धातुः भवति वरप्रत्ययः, आकारस्य ह्रस्वः अकारः। गह्वर।
अग्रे च कथयति गाहृविलोडने इत्यस्मादिति भावः। गह्वरं गण्डशैलास्तु इत्यमरः। गण्डः शैलः इत्यादयः अर्थाः भवन्ति। अग्रे दृश्यते कट्वरशब्दः सूत्रे। तत्र कटे वर्षादौ इति मूले उक्तं खलु। कट्वरं व्यञ्जनं कथयति कटे वर्षादौ अस्मात् प्रत्ययः व्याख्याता अपि कथयति। ततः संयद्वर मूले नाम सूत्रे अन्तिमः शब्दः अस्ति खलु संयद्वरः। मूले कथयति यमेरतकारः संयद्वरो नृपः। तत्र समुपसर्गपूर्वकात् यमधातोः वर्च श्वरच प्रत्ययः धातोः मकारस्य च दकारादेशः संयद्वरः नृपः इति। संयद्वरे इत्यत्राह यमेरदकारः इति। अस्तु अग्रे मूले किं कथितवान् पदेः सम्पद्वर इत्येके नाम केचन अत्र संयद्वर इति न सम्पद्वर इति केचन पठन्ति नृपार्थे एव, परन्तु संयद्वरः इत्यपि दृश्यते इत्येव वस्तुतः दृश्यते। केचन इति केचन इति उक्त्वा अन्येषां केषाञ्चन मते इति अर्थः अत्र बोधितः तावदेव इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता सूत्रं प्रति इङ्गितं करोति। इणसिञ्जि मूले सूत्रं पश्यामः चेत् इणसिञ्जिदीं शविभ्यो नक् तथा नास्ति। नीङु उकारः अस्ति सः मम पुस्तके तथा स्फुटः नास्ति, उकारत्वेन तत् परिवर्तनीयं। पुनः पठामि। इणसिञ्जिदीङु शविभ्यो नक् इति। तत्र इण इति इणसिञ्जिदीङु इणसिञ्जिदीङु शिविभ्यः दीङुष्यविभ्यः इणसिञ्जिदीङुष्यविभ्यः इति पञ्चमी बहुवचनान्तं भवति नक् इति प्रथमान्तं। तत्र व्याख्याता कथयति इण गतौ षीयबन्धने जिजये दीं क्षये उषदाहे अवरक्षणे षड् वर्तन्ते खलु। एभ्यः नक् स्यात् इत्यर्थः। नक् इति प्रत्ययः भवति इति अर्थो भवति अत्र। कित्वान्न गुणः एवं खलु। इन इति अग्रे किमुक्तवान् इनः सूर्ये नृपे पथ्यौ। तर्हि इ धातोः नक् इ न विभक्तिकार्ये कृते इनः इति सिद्ध्यति। कोऽर्थः सूर्यः इति अर्थः। अपि च नृपः पतिः एतावन्तः अर्थाः अत्र वर्तन्ते। अग्रे सिनः काणः षीयबन्धने इति धातुः सि धातोः नकि सिनः इति। तथा जि धातोः जिनः अर्हन् मूले कथयति जिनः अर्हन्। व्याख्याता कथयति मारजिल्लोकजिज्जिनः इत्यमरः। मूले तु उक्तं खलु जिनः अर्हन् इति। जयशीलः पूजार्हः योग्यः एते अर्थाः अत्र अवगन्तव्याः। तथा दीङ् धातोः न कि दीनः। व्याख्याता दीन इति निस्वस्तु दुर्विधो दीनो दरिद्रो दुर्गती अपि सः दुर्गति ईपि इति स्यात् वस्तुतः।
वस्तुतः लेखनशैली सम्यक् नास्ति, कोशः द्रष्टव्यः। दुर्गतीपि अर्थात् कोऽर्थः दुर्गति इपि इति वा अथवा अपि इति वा, अपि इति स्यात् इत्यमरः। अतः दुर्गतीपि इति लेखनापेक्षया प्रायः अत्र सन्धिकार्यं वा इति ईदुदेद्विवचनं प्रगृह्यम्, अतः एव दुर्गत्यपि इति न कृतम्। अस्तु, अतः तद्योतकः एव अवग्रहः। अस्तु, नाम व्याख्यायां मया उच्यमानमस्ति। दीनशब्दः साधितः अग्रे अस्ति धातुः उष् इति, ततः न कि उष्ण इति सिद्ध्यति। तत्र उष्णः इत्यस्य अर्थः ज्ञायते, शीतविरुद्धगुणविशेषः। अग्रे अवरक्षणे इति भवति, ऊन इति एवं खलु। व्याख्याता कथयति अवधातोः रूपं न कः कित्वा तज्ज्वरत्वर इत्यूठ्। तेन ज्वरत्वरस्रिव्यविमवामबुधायाश्च ऊढ इति भवति। अतः ऊन तच्च अकारवकारयोः स्थाने भवति। ऊनः इति रूपं भवितुम् अर्हति। ऊनः नाम न्यूनः, अपर्याप्तो वा इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं दृश्यते फेनमीनौ इत्यस्ति। फेनमीनौ इत्यत्र एकमेव पदं प्रथमविभक्तेः द्विवचनान्तं भवति। फेनश्च मीनश्च फेनमीनौ। मूले तु उक्तम् एतौ निपात्येते। व्याख्याता कथयति स्फायि वृद्धौ मीयहिंसायाम् आभ्यां न कि एतौ निपात्येते इत्यर्थः। कथयति आद्ये नाम आद्यशब्दे स्फाय इत्येतस्य फे इति आदेशः निपात्यते। तदेव मूले उक्तं खलु स्फायते फेनः। व्याख्याता अग्रे कथयति डिण्डीरोरब्धि, डिण्डीरोधि नाम डिण्डीरः अब्धि कफः फेनः इत्यमरः। अब्धेः कफः फेनः इति भवति, समुद्रस्य कफः। एवं खलु। मीनः इत्यत्र तु किमुक्तं मीयहिंसायाम् इत्यतः न कि मीन इति, ततः विभक्तिकार्ये कृते मीनः इति सिद्ध्यति। सम्यक् इत्यस्ति। ततः अग्रे सूत्रं भवति कृषेर्वर्णे इत्यस्ति। कृषेः इति पञ्चम्यन्तं भवति, वर्णे इति सप्तम्यन्तं भवति। इण्सिञ्जि इत्यादि सूत्रात् नक् इति अनुवृत्तं भवति। व्याख्याता कथयति कृषविलेखने अस्मात् वर्णे अभिधेये नक् स्यादित्यर्थः। नक् इति प्रत्ययो भवति। कृष न णत्वं रसाभ्यां नोणः समानपदे कृष्ण तत्र विभक्तिकार्ये कृते कृष्णः इति रूपं सिद्धं भवति। वर्णार्थे इदं या तु संज्ञा तत्र तु कृष्णः अस्य अस्ति वर्णः इति कृष्णः इति वा वक्तुं शक्यते। प्रकारान्तरेण वा व्युत्पत्तिः श्रीकृष्णस्य व्यक्तिविशेषस्य चिन्तनीया अथवा। अस्तु, ततः व्याख्याता अग्रे कथयन् अस्ति कृष्णे श्यामलमेचकाः इत्यमरः। अमरकोशे एवं पर्यायशब्दाः अपि दृश्यन्ते इति भावः। अग्रे सूत्रं पठामः। बन्धेर्प्रधिबुधी च इत्यस्ति। सम्यक्। तत्र बन्धेः इति पञ्चम्यन्तं पदं भवति, प्रतिबुधी इति प्रथमाद्विवचनान्तं भवति।
च इति अव्ययपदं भवति। तत्र आम् इण् सिञ्जिति सूत्रात् नक् इत्यनुवर्तते। व्याख्याता कथयति बन्धबन्धने अस्मात् नक् स्यात् प्रकृतेः बुधि ब्रधि इत्येतौ च आदेशौ इत्यादेशौ च भवत इत्यर्थः इति कथयति व्याख्याता। सम्यक्। तत्र उदाहरणं पश्यामि। एकम् उदाहरणमस्ति बध्नः। बन्धधातुरेव नक् प्रत्ययः ब्रधि इति। ब्रधि इत्यत्र इकारः उच्चारणार्थः। अतः ब्रध्न विभक्तिकार्ये कृते ब्रध्नः इति सिद्ध्यति। ततः बुध्नः इति अस्ति। एतेनैव बुधि इति आदेशो विभवति खलु, तत्रापि इकारः उच्चारणार्थः। अतः बुध्न विभक्तिकार्ये कृते बुध्नः इति सिद्ध्यति। सम्यक्। ततः अग्रे आम् अस्मिन् सूत्रे तावानेव विशेषः। व्याख्यातरा किमपि अन्यत् कोशवाक्यम् उच्यमानमस्ति खलु भास्करो हस्करो बध्नः ब्रध्नः इत्यमरः इत्युच्यते। नाम सूर्यस्य नाम भवति बुध्न इति। शिरोग्रं शिखरं वा नामूलं बुध्नोऽङ्घ्रिनामकः इत्यमरः। एते च अर्थाः बुध्नशब्दस्य भवन्ति। शिरोग्रं वा शिखरं वा मूलं वा इत्यादिकम्। अस्तु, अग्रिमं सूत्रं पश्यामः। तत्र कथयति धाप्रुवस्यज्यतिभ्यो नः इत्यस्ति। तत्र धाप्रुवस्यज्यतिभ्यः इति पञ्चमीविभक्तेः बहुवचनान्तमिदं भवति। नः इति प्रथमान्तं भवति। सम्यक्। तत्र धाप्रु इत्यादि प्रथमे पदे प्रथमं पदं पञ्चमीविभक्ते बहुवचनान्तम्। अत्र इतरेतरयोगद्वन्द्वः भवति। व्याख्याता परिगणयति अर्थसहितान् धातून् डुधाय धारणपोषणयोः पृपालनपूर्णयोः वसनिवासे अजगतौ अतसातत्यगमने एभ्यः न प्रत्ययः इत्यर्थः। न इति प्रत्ययः। पूर्वं नक् आसीत्, अत्र न अस्ति। व्याख्याता कथयति न कि प्रकृते न प्रत्ययविधानं वेन इत्यादौ गुणार्थं वस्न इत्यत्र सम्प्रसारणा भावार्थञ्च। एवं खलु। धान इत्यत्र अमरकोशमाः। धा इत्येतस्मात् न प्रत्यये टापि च धाना इति सिद्ध्यति। किमाह धाना भृष्टयवे स्त्रियः अपि च नित्यबहुवचनान्ते भवतीदं प्रायः। पश्यामः। तत्र भृष्टयवे स्त्रियः इति उच्यमानं वर्तते खलु। बहुवचननिर्देशः खलु क्रियमाणः वर्तते। अतः बहुवचने एव अयं शब्दः प्रयुज्यते वा इति भाति। मूले तु धानाः भृष्टयवे धान तत्र शाकल्यलोपः अवगन्तव्यः। ततः वस्न इति वस्नमूल्ये वेतने च अग्रिमः धातुः अस्ति खलु वस् न। व्याख्याता कृते मूल्यं वस्नोऽप्यवक्रयः इत्यमरः इति। ततः अजेर्वी इति कथयति। नाम अग्रे धातुः कः वर्तते
अजगतौ इति अस्ति। तर्हि वि मूले कथयति किल अजेर्वि नाम केन अजेर्व्यगहेपोः इत्यनेन तदेव व्याख्याता अपि कथयति अजेर्वि आदेशः। वेनः इति कथयति। तर्हि वि न गुणः भवति वेनः सार्वधातुकार्धातुकयोः इत्यनेन इति बहवः। अतसातत्यगमने इति अस्ति गमने इति अस्ति खलु अग्रिमः धातुः अति एवं रीत्या निर्दिष्टः वर्तते यः न प्रत्यये अत्नः मूले उक्तम् आदित्यः आदित्यस्य तर्हि अत्नः इत्यपि नाम भवति संज्ञा भवति इति। मूले इतोपि कथयति बाहुलकात् शृणोतेः श्रोणः पङ्गुः। तर्हि शु धातोः न गुणः श्रो न णत्वं श्रोण विभक्तिकार्ये कृते श्रोणः इति सिद्ध्यति पङ्गुः इत्यर्थो भवति। व्याख्याता कथयति पृश्निरल्पतनौ श्रोणः पङ्गौ मुण्डस्तु मुण्डिते इत्यमरः इति अत्र विशेषो भवति। अग्रिमं सूत्रं पश्यामः। लक्षे रट् च इत्यस्ति। लक्षेः इति पञ्चम्यन्तं भवति अट् इति प्रथमान्तं भवति च इति तु औव्ययं भवति। तत्र धातृवस्यजि इति सूत्रात् नः इत्यनुवर्तते। व्याख्याता कथयति लक्षदर्शनाङ्कनयोः लक्ष आलोचने आभ्यां चुरादि ण्यन्ताभ्यां न प्रत्ययः स्यात् इत्यर्थः। अडागमश्च प्रकृतेः। तर्हि तत्र लक्ष्मण इति रूपसिद्ध्यर्थमाः चान् मुडिति मूले आदौ किमुक्तं लक्षेश्चुरादिण्यन्ता नः स्यात् तस्य अडागमश्च चान् मुडित्येके। तर्हि लक्षणं लक्ष्मणं नाम्नि चिह्ने द्वे इति। तर्हि लक्षणम् इत्यत्र लक्षधातोः न प्रत्ययः तस्य च मुडागमः लक्ष नैव मुडागमः अत्र नास्ति अत्र अडागमः लक्ष आ न लक्ष अन मेलनेन लक्षान अटकुवाङ् इत्यनेन णत्वे सति लक्षण इति सिद्ध्यति। सम्यक् लक्ष्मणम् अत्र मुट् भवति अतः लक्ष्म न अडपि भवति मुडपि भवति तथा न तथैव खलु वक्तव्यम् अन्यथा लक्ष्मण इति स्यात् अडपि भवति मुडपि भवति आदौ अट् कर्तव्यः तदनन्तरं मुट् कर्तव्यः अनवः अतः लक्ष्मण ततः णत्वे सति लक्ष्मण इति सिद्ध्यति। सम्यक् तत्र मूले कथयति लक्षणं लक्ष्मणं नाम्नि चिह्ने च लक्षणो लक्ष्मणश्च रामभ्राता रामस्य भ्रातुः अर्थे अपि इदं प्रयुज्यते नाम तस्य नाम वर्तते लक्ष्मण इति। अग्रे कथयति लक्षण हंसयोषायां हंस उषायां सारसस्य च लक्ष्मण इत्यपि अर्थान्तराणि अथवा पर्यायशब्दान्तराणि अत्र दृश्यन्ते इति अयं विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमधुना पठामः। सूत्रं भवति वनेरिच्चोपधायाः इत्यस्ति। तत्र वनेः इति पञ्चम्यन्तं भवति इति प्रथमान्तं भवति
च इति अव्ययं भवति, उपधायाः इति षष्ठ्यन्तं भवति। प्रकृते धातृ इत्यादि सूत्रात् नः इत्यनुवर्तते। तत्र एवं सूत्रार्थं कथयति व्याख्याता। वनषणसम्भक्तौ धातुद्वयम् अस्मान् न प्रत्ययः। वने रिच्योपधायः, वन इत्येव खलु वक्तव्यः। तर्हि षण इति प्रकृते किमर्थम् उक्तः इति तु द्रष्टव्यं। तथा न भवति खलु। यदा वनेः इच्योपधायः, तत्र वन इत्येव सूत्रे वर्तते खलु। अतः षण इति किमर्थम् आनेयः? अतः वनसम्भक्तौ इत्येव वक्तव्यं। पश्यामः, वनसम्भक्तौ अस्मान् न प्रत्ययः, उपधायः इत्युञ्चेत्यर्थः। तर्हि वन न एवं खलु। उपधा अकारः, तस्य इत्त्वं। विन न गुणः, लघुपधगुणः। वेन न, वेन्न अदन्तलक्षणे टापि सति वेन्न इति सिद्ध्यति। अर्थः कः? नदी इति। वेन्न नदी, सम्यक्। ततः उपधायाः इत्त्वे गुणः इति उक्तमेव भवतु इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। तत्र कथयति मूले व्याख्यायाञ्च सिवेष्टेर्यू च इत्यस्ति। तत्र सिवेः इति पञ्चम्यन्तं भवति, टेः इति षष्ठ्यन्तं भवति, यू इति प्रथमाकं पदं भवति, च इति अव्ययपदं भवति। धातृ इति सूत्रात् इत्यादि सूत्रात् नक् इति अनुवर्तते। व्याख्याता कथयति शिवुतन्तुसन्ताने अस्मान् न प्रत्ययः, नक् इति न क्षन्तव्यः। टेरिव इत्यस्य, नाम इव इति यः टि इति अस्ति भागः, तस्य स्थाने यू इति आदेशश्च इत्यर्थः। तर्हि सिव् न, टेः यू आदेशः, स यू न स्यू न कथयति। स्यू इत्यत्र यू आदेशे कृते सार्वधातुकार्धधातुके इति गुणमाशङ्क्याः दीर्घोच्चारणसामर्थ्यादिति मूले पश्यन्तु। दीर्घोच्चारणसामर्थ्यान्न न गुणः, अन्यथा गुणः एव अपेक्षितः। यदि स्यो न इत्येव अपेक्षितं चेत् ह्रस्वमेव उच्चारयेत्, मात्रागौरवं किमर्थं कुर्यात्? कथयति, तदेव कथने अस्ति। यदि गुण इष्टस्तर्हि यु इति ह्रस्वमेव विदधीता, गुणे कृते विशेषाभावात्। एवं सति दीर्घोच्चारणं गुणाभावार्थं विज्ञायते, विज्ञायेत इति भावः। एवं खलु इत्यस्ति। स्यून आदित्यः इति मूले उक्तं, नाम अस्य शब्दस्य आदित्यः इति अर्थो भवति इति भावः। सम्यक्। अग्रे कथयति ननु तर्हि कथं स्योन इति अत्राह बाहुलकात् केवलो न इति, नाम बाहुलकात् केवलः न एव भवति, यु इति न भवति। यु आदेशरहितः इत्यर्थः। एवञ्च न प्रत्यये छ्वोः वस्य ऊठि का अस्ति इति जाता, सिव न वस्य ऊठ् क्रियते। तत्र सि उ न, गुणात् पूर्वम् अन्तरङ्गत्वात् यणि गुणे च यण क्रियते। स्यू न, तदनन्तरं गुणः, स्यो न, गुणे च रूपमिति भावः, स्योन् इति सिद्ध्यति। स्योनः इत्यपि भवति, आदित्यार्थे रूपद्वयं भवति। स्यूनः स्योनः इति रूपद्वयमपि भवति इति भावः। सम्यक्। अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः।
व्याख्याता इंगितं करोति कृ वृजि दृ कृ वृजि सिदृ मूले पश्यामश्चेत् कृ वृजृ सिदृन्यनिस्वपिभ्यो नित् इत्यस्ति। तत्र कृ वृजृ सिदृपन्यनिस्वपिभ्यः इति पञ्चमी विभक्ते बहुवचनान्तं भवति। नित् इति प्रथमान्तं भवति। प्रकृते धाप्रुवस्य इत्यादि सूत्रात् नः इति अनुवर्तते। व्याख्याता कथयति कृ विक्षेपे बुनीयवर्णे वृ इति पाठयतु वृवर्णे दृशवयोहानौ षियबन्धने द्रुगतौ पनस्तुतौ अनप्राणने निष्वपशये एभ्यः न प्रत्ययः स्यात् स च नित् इत्यर्थः। न प्रत्ययस्य नित्वं प्रतिपाद्यते, नित्वम् अतिदिश्यते। वृधातोः विषये पाठभेदः दृश्यते इति कथयति। नाम किमुक्तवान् वृवर्णे इति वृ इति अस्ति खलु अनन्तरं वृ इति पाठयतु वृवर्णे। कः अभिप्रायः? वृ इत्येव यदि पाठः दृश्यते तर्हि तु वृवर्णे इति धातुः अवगन्तव्यः इति वा? तर्हि अस्य पुरतः कदाचित् सूत्रे वृञ् इति पाठः स्यात् वा? अतः एव पाठभेदं चर्चां कुर्वन् अस्ति। परन्तु वृ इत्यनेन वृ इत्येतस्य ग्रहणे तु ग्रहणं कथं क्रियमाणम् अस्ति इति तु द्रष्टव्यं। कथयन् अस्ति खलु वृ इति पाठयतु वृवर्णे इति। अस्तु पश्यामः। नित्वं स्वरार्थम् इत्युक्तवान्। तर्हि कृ धातोः न प्रत्यये कर्णत्वे कर्णः इति सिद्ध्यति। एवं खलु इन्द्रियविशेषोऽपि भवति। वृ धातोः वर्णः व्याख्याता कथयति रसाभ्याम् इति णत्वं नाम कर्ण इत्यत्र वर्ण इत्यत्रापि तथैव। ततः जृ धातोः जर्णः चन्द्रे च वृक्षे च नाम चन्द्रार्थे वृक्षार्थे च जर्णशब्दः प्रयुज्यते इति भावः। दृ धातोः द्रोणः गुणः भवति धातोः णत्वं। ततः पन धातु पनस्तुतौ पन न पन्न पन्नो नीचैर्गतिः नीचकर्मविशेषः पन्नः इत्युच्यते। अथवा नीचैः गतिं करोति यः सर्पः इत्यादिः। ततः स्वप् अस्मात् धातोः न प्रत्यये स्वप्नः स्वप् न स्वप्न स्वप्नो निद्रा स्वपो नन् इति अष्टाध्याय्याः सूत्रेण अपि सिद्ध्यति खलु। इमानि उदाहरणानि अत्र भवन्ति। अग्रे सूत्रं भवति धेट इच्चा इति। तत्र धेटः इति पञ्चम्यन्तं भवति, इति प्रथमान्तं भवति, च इति अव्ययं भवति। धाप्रुवस्येति सूत्रात् न इति अनुवर्तते। व्याख्याता कथयति धेटपाने अस्मान् न प्रत्ययः स्यात् इकारश्चान्तादेशः इति। अतः धे न इति जायते। ततः एकारस्य इकारादेशः नैव, परन्तु प्रकृते आत्वं प्राप्तं भवति आदे च उपदेशेषु। तस्य बाधद्वारा तस्य बाधं कृत्वा एकारस्य इत्वं भवति।
पुनः गुणः भवति तस्य इकारस्य, नाम अन्ततः एकारः एव लभ्यते। इत्थविधानसामर्थ्यात् प्रकृते पुनः तत्र गुणः तु न भवति, क्षन्तव्यम्, आत्वं तु न भवति। अतः धे न धेन विभक्तिकारे कृते धेनः, धेनः सिन्धुर्नदी धेन, पुल्लिङ्गे अपि अस्ति स्त्रीलिङ्गे अपि वर्तते। पुल्लिङ्गे सिन्धुः इति अर्थः भवति, स्त्रीलिङ्गे धेन इति च अर्थः भवति। सम्यक् अग्रे कथयति, इत्वाविधाने तु, नाम इत्वस्य अविधाने तु आदेच इत्यात्मं स्यात् इति भावः। अस्तु, सः विषयः उक्तः एव। अग्रिमं सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति, त्रिषिशुरिसिभ्यः, मूले पश्यामश्चेत् त्रिषिशुरिरसिभ्यः कित्। व्याख्यात्र त्रिषिशुरिसिभ्यः इति, नाम तत्र लेखनदोषः, टङ्कणदोषः जातः प्रायः। वस्तुतः त्रिषिशुषिरसिभ्यः इति भवति। व्याख्यात्र किमुक्तं, त्रिषिशुरि इति उच्यमानमस्ति, तथा नास्ति खलु। सूत्रमस्ति त्रिषिशुरिरसिभ्यः इति, पञ्चम्यन्तं पदं भवति, कित् इति प्रथमान्तं भवति। व्याख्याता कथयति, त्रिषि अर्थात् इञित्पृषा पिपासायाम् इति धातुः पिपासार्थे भवति। शुषि अर्थात् शुषशोषणे, रसि अर्थात् रसशब्दे, एभ्यः न प्रत्ययः स्यात् स च किदित्यर्थः। कित्वात् गुणः न भवति, तृष्णेति तदेव कथितं, कृत्वान्न गुणः, तृष् न तृष्णत्वं भवति, अदन्तलक्षणटापि सति तृष्णा इति सिद्ध्यति। ततः शुषधातोः न कि शुष्णः, कोऽर्थः, सूर्यः वह्निश्च। रसधातोः न प्रत्यये नक् इति न इत्येव, तस्य कित्वं भवति, सः विषयः भिन्नः, परन्तु प्रत्ययस्तु न इत्येव। रस्नः, सकारव्यवधानात् णत्वं न भवति, रस्नं द्रव्यम् इति भावः। अग्रिमं सूत्रं पश्यामः। सुञो दीर्घश्च इत्यस्ति। सुञः इति पञ्चम्यन्तं, दीर्घः इति प्रथमान्तं, च इति अव्ययपदं भवति। तत्र धाभृवस्येत्यादिसूत्रात् न इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति श्रूय अभिषवे अस्मान् न प्रत्ययः स्यात् धातोर्दीर्घश्चित्यर्थः। तर्हि सु न दीर्घः, सून अदन्तलक्षणेटापि सूना इति भवति। मूले कथयति खलु, सूना वधस्थानम्, ओहो तथा। शून्य अभिषवे धातुः, परन्तु अस्तु, धातोः अनेकार्थत्वं। व्याख्याता अग्रे कथयति, दीर्घविधिसामर्थ्यान्न गुणः। अस्तु, किदित्यनुवर्तनाद्वा, अस्तु, सूनाधो जिह्विकापि च इत्यमरः, मूले तु उक्तं वधस्थानम् इति। ततः अग्रे सूत्रं, रमेस्तचा, रमेः पञ्चम्यन्तं त इति अविभक्तिकं पदं, च इति अव्ययं भवति। धा प्रूस्वेत्यादितः न इति अनुवर्तते। कथयति अर्थं, रमुक्रीडायाम् अस्माण्यन्तात् न प्रत्ययः स्यात्, तकारान्तो देशश्च इत्यर्थः। तर्हि रम् न धातोः तकारः, रत् न रत्न, रमयति इति रत्नम् इत्युक्तं। कथयति, रमेति ण्यन्तस्य निर्देशः, मित्वात् उपधा ह्रस्वः,
अत एव रमयति इति रत्नम् इति उच्यते खलु इति अयं प्रयोगः विशेषः। अग्रिमं सूत्रं व्याख्याता इङ्गितं करोति रास्ना सास्ना सास्रा रास्ना शास्त्रा इति किमपि अस्तु सास्ना इत्येव अस्ति मूले। व्याख्यानं तु पाठः किञ्चित् अशुद्धः दृश्यते। भवतु सूत्रं पठामः। रास्ना सास्ना स्थूणा वीणाः इति सूत्रं भवति। प्रथमविभक्तेः बहुवचनान्तं पदं भवति, इतरेतरयोर्द्वन्द्वः च अत्र भवति। रास्ना सास्ना स्थूणा वीणा एतेषां शब्दानां व्याख्याता कथयति रस आस्वादने शस षष्टि स्वप्ने ष्ठागतिनिवृत्तौ वी गतिव्याप्तिप्रजनादिषु एभ्यः न प्रत्यये इत्थन्निपात्यन्ते इत्यर्थः। नाम निपातनम् एतेषां शब्दानां क्रियते। तर्हि प्रथमः शब्दः कः? रास्ना इति गन्धद्रव्यम् इति भावः मूले उक्तं खलु। व्याख्याता कथयति रसधातोः न प्रत्यये उपधः दीर्घ इति भावः। तर्हि रस् न उपधः दीर्घ रास्न रास्न अदन्तलक्षणटापि रास्न नाकुली सरसा रास्ना इत्यमरः इति अपि सन्ति पर्यायशब्दाः, परन्तु मूले किमुक्तं गन्धद्रव्यम् इति। ततः सास्ने इति उपधः दीर्घो निपात्यते। धातुः कः? सस् इति। सस् न शोपदेशः शस् इति चेत् तर्हि अथवा सस्ति इति अपि उक्तवान् व्याख्याता किमपि। सस् इति धातुः चेत् तर्हि न प्रत्यये सस् न उपधः दीर्घ सास्ना सास्ना तु गलकम्बले इत्यमरः। एवं खलु। सास्ना ककुदुखुर्विषाण शब्दाः तत्र पस्पशाह्निके आयान्ति खलु। गोः गलकम्बलं भवति खलु, सास्ना इत्युच्यते। ततः स्थूणा गृहस्तम्भः इति। प्रकृते तु ष्ठागतिनिवृत्तौ इति धातुः तदेव कथयति ष्ठागतिनिवृत्तौ इत्यस्य रूपं प्रत्ययसंनियोगेन धातोः ऊत्वं प्रत्ययस्य णत्वं च निपात्यते। स्थूणा स्तम्भे च वेश्मनः इत्यमरः। गृहस्तम्भः इति मूले उक्तं। स्थूणा गृहस्तम्भः। वीणावल्लकी वीधातोः तदेव वीधातोः रूपं णत्वं निपात्यते इत्यर्थः इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं भवति गादाभ्याम् इष्णुचु। गादाभ्याम् इति पञ्चम्यन्तम् इष्णुच् इति प्रथमान्तं भवति। व्याख्याता कथयति गई शब्दे गा अर्थात् गई शब्दे दा अर्थात् डुदाने दाने आभ्याम् इष्णुच् प्रत्यय इत्यर्थः। एवं खलु। अतः गेष्णुर्गायनः देष्णुर्दाता इत्युच्यते। गेष्णु तर्हि गई आम् इष्णुतः इष्णु खलु अवशिष्यते। गई इष्णु आत्वं गा इष्णु आदेश उपदेशेषति। एवं खलु। गुणः गेष्णु आदगुणे रूपं गेष्णुर्गायनः इत्युच्यते। यः गायनं करोति अर्थात् गायकः इति भावः। अग्रे देष्णुर्दाता दा धातोः विष्णुश्च दाता इति अर्थः भवति। गुणः भवति अत्रापि। अग्रे कृत्तिषूभ्यां क्स्नः
इति सूत्रं भवति। कृत्यशूभ्याम् इति पञ्चम्यन्तं, क्स्नः इति च प्रथमान्तं पदं भवति। तत्र व्याख्याता कथयति कृतीछेदने अशुव्याप्तौ आभ्यां क्स्नप्रत्यय इत्यर्थः। तर्हि कृत् कृति इति ईदित् वर्तते खलु, अतः कृत् क्स्न इत्येतस्य स्न इति अवशिष्यते। कृत्स्नम् इति कित्वान् नोपधागुणः इति भावः। कृत्स्नम् अर्थात् समग्रं सम्पूर्णं वा। अशधातोः क्स्न अश् स्न खलु व्रश्चभ्रस्य इति सूत्रद्वारा शकारस्य षत्वं, ततः षडोः कहसि प्रत्ययस्य सकारस्य षत्वम्, अक्षण विभक्तिकारे अक्षणम् अखण्डम् इति मूले उक्तं। तदेव व्याख्यातापि प्रक्रियाम् उक्तवान्। वृश्चेति षत्वे षडहोरिति कत्वे कवर्गात् परत्वात् षत्वे रसाभ्यामिति णत्वे च रूपं। सम्यक्। अक्षणम् अखण्डम् इत्यर्थः। अग्रे सूत्रं तिजेर्दीर्घश्च। तीक्ष्णमिति लक्ष्यं वर्तते। तिजेः इति पञ्चम्यन्तं, दीर्घः इति प्रथमान्तं, च इति अव्ययं, क्स्न इति अनुवर्तते। तिजनिशाने अस्मात् क्स्नप्रत्ययः धातोर्दीर्घश्च इत्यर्थः। एवं किल अस्ति। अतः तत्र तिज् क्स्न, तिज् स्न धातुः दीर्घः, तीज् स्न खरिज इत्यनेन चर्त्वायन आदौ तत्र चोह्कु इत्यनेन जकारस्य ककारः, तस्य चर्त्वेन ककारः। तीक् स्न षत्वं, तीक्ष्ण णत्वं, तीक्ष्ण विभक्तिकार्ये कृते तीक्ष्णम् इति सिद्ध्यति। अग्रे सूत्रं श्लिषेरच्चोपधायाः। श्लक्षणमिति लक्ष्यं वर्तते। श्लिषेः इति पञ्चम्यन्तम्, अत् इति प्रथमान्तं, च इति अव्ययम्, उपधायाः इति षष्ठ्यन्तं। सूत्रार्थं कथयति व्याख्याता। श्लिष आलिङ्गने अस्मात् क्स्नप्रत्ययः धातोरुपधायाः आकारश्च इत्यर्थः। सम्यक्। तत्र श्लिष न क्स्न इत्यस्य अनुवर्तनं भवति खलु, तस्य स्न इति अवशिष्यते। श्लिष स्न उपधायाः आकारश्च इत्यर्थः इत्युक्तं खलु। आकारः इति नास्ति खलु, श्लिषे रच्च अदौ अत्वं भवति, अतः श्लष इति। अतः व्याख्यात्रा यद् आकारः इत्युक्तः सः परिष्करणीयः अ इत्येव। अतः श्लष स्न प्रकृते धातौ अन्ते श्लिष इति अस्ति खलु। श्लिष नाम मूर्धन्यान्तः, अस्य षकारस्य षडः कः इत्यनेन कत्वं। श्लक् सा श्लक् स्न कत्वं न भवति, सत्यं। श्लक् स्न सकारस्य षत्वं, श्लक् क्ष्ण णत्वं, श्लक्ष्ण विभक्तिकार्ये कृते श्लक्षणम् इति रूपमत्र सिद्धं भवति। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं वर्तते। तत्सूत्रमादाय वयम् अग्रिमे पाठे विचारणं करिष्यामः। तत्सूत्रम् अग्रे पठिष्यामः। अत्रैव अद्यतनपाठः उपसंहृतिं प्रति नीयते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र
उणादिषु तृतीयस्य अस्य पाठस्य क्षन्तव्यः तृतीयस्य अस्य पादस्य प्रथमः एषः पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।